अथ श्रीदेवी ध्यानरत्नमाला ॐ नमो भवान्यै भक्तानुग्रहकारिणी भगवती देवाधिदेवेश्वरी दीनानाथ कृपावती स्वजननी भक्तानुरक् सती सुरनुता सर्वेश्वरी सर्वदा भूयान्नो वरदा सदा ह्यभयदा कामेश्वरी कामदा वराङ्कुशौपाशमभीतिमुद्रा करैर्वहन्तीं कमलासनस्था बालार्ककोटिप्रतिभां त्रिनेत्रां भजेहमाद्यां भुवनेश्वरीम् ताम। माता भवानी च पिता भवानी बन्धुर्भवानी च गुरुर्भवानी विद्या भवानी द्रविणम् भवानी यतो यतो यामि ततो भवानी श्रीशङ्खचक्रमुसलाम्बुजयुग्महस्ताम् नागेन्द्रहारबलयाङ्कितकण्ठमाला सिन्दूरकुङ्कुमसहस्रमरीचिदीप्ता श्रीशारिकाम् त्रिनयनाम् हृदये स्मरामि बालार्ककोटिद्युतिमिन्दुचूडाम् वरासिचक्राभयबाह्यमाद्याम् सिंहाधिरूढाम् शिबवामदेहोलीनां भजे चेतसि शारिकेशी या कुन्देन्दुतुषारहारधवला या शुभ्रवस्त्रान्विता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करप्रभृतिभिर्देवै सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषड्यापहाीर्वेदमुखी फलमुखी नित्यं च निद्रामुखी नानारूपधरी सदा जयकरी विद्याधरीशङ्करी गौरी पीनपयोधरी रिपुहरी मालास्थिमालाधरी सा पातु सरस्वती भगवती निःशेषजाड्यापहा या देवी शिवकेशवादिजननी या वै जगद्रूपिणी या ब्रह्मादिपीपीलिकान्तजनतानन्दैकसन्दायिनी या पञ्चप्रणमन्निलिम्पनयनी या चित्कला मालिनी सा पायात् परदेवता भगवती श्रीराजराजेश्वरी या मायामधुकैटभप्रमथिनी या माहिषोन्मूलिनी या धूम्रेक्षणचण्डमुण्डमथिनी मा या र बीजाशिनी शक्तिः शुम्भनि शुम्भ दैत्यदलिनी या सिद्धलक्ष्मीः परा सा देवी नवकोटिमूर्तिसहिता मां पातु माहेश्वरी या खड्गम् डमरुम् त्रिशूलपरशुम् खट्वाङ्गपाशौ गदाम् चक्रमुद्गर चापवाणवरदाभीतिः कपालाङ्कुशौ ध ते तोमरपुस्तके च मुसलन् दोर्भिर्दशाष्टादिभिर्देवीभिः परिवारिता शशिधरा सा शारिका पातु नः बीजैः सप्तभिरुज्ज्वलाकृतिरसौ सप्त सप्ति द्युतिः सप्तर्षिप्रणताङ्घ्रिपङ्कजयुगा या सप्त लोकार्तिहृत् काश्मीरप्रवरेश मध्यनगरी प्रद्युम्न पीठे स्थिता देवी कसंयुता भगवती श्रीशारिका पातु नः ब्रह्माणम् च पुरन्दरम् शिवहरि मुनीन् या दृष्ट्या दयया विलोकयति सा देव्य अंबिका पर्वती चक्रस्थानिज बोधभासित जगत् सर्वगा सांद्रानंद प्रदा परा भगवती आयात सदाशारिका भक्तानां सिद्धिदात्री नलिनयुगकरा श्वेतपद्मासनस्था लक्ष्मीरूपा त्रिनेत्रा हिमकरवदना सर्वदैत्येन्द्रहन्त्री वागीशी सिद्धिकर्त्री सकलमुनिजनैः सेविताया भवानी नौम्यहं नौम्यहं त्वाम् हरिहरप्रणताम् शारिकां नौमि नौमि आरक्ताभां त्रिनेत्रां मणिमुकुटवतीं रत्नताटङ्करम्याम् हस्ताम्भोजैः सपाशाङ्कुशमदनधनुः सायकैर् विस्फुरन्ति आपीनोत्तुङ्गभक्षोरुहतटविलुठत्तारहारो ज्वलाङ्गीम् ध्यायाम्यम्भोरुहस्थाम् अरुणविवसनामीश्वरीमीश्वणाम् ज्वालापर्वतसंस्थिताम् त्रिनयनाम् पीठत्रयाधिष्ठिताम् ज्वालाडम्बरभूषिताम् सुवदनाम् नित्यामदृश्याम् जनैः षट्चक्राम्बुजमध्यगाम् वरगदाम्भोजाभयान्बिभ्रती चिद्रूपां सकलार्थदीपनकरीं ज्वालामुखीं नौम्यहम् दैत्यानाम् भटकोटिकोटिमुकुटाटोपानधः कुर्वतीम् विघ्नानाम् कटकान्यतेवकटुकान्यापाटयन्तिम् स्फुटम् भक्तानामभयम् वरम् च दधतिम् शान्तात्मनाम् सर्वदा षड्वक्त्रेण जिताम् क्रियाविहरतो ज्वालामुखीम् नौम्यहम् ब्रह्माणम् मधुकैटभौ बधपरो सन्त्रासयन्तौ परम् नानारूपधरावतीव भयदौ स्थूलोन्नतौ संयुगे तौ हत्वा विनिवर्तिताम् कृतवतीम् तन्मेदसा मेदिनीम् सर्वेषां शुभदायिनीं भगवतीम् ज्वालामुखीं नौम्यहम् सैन्यानां महिषासुरस्य मृतिदाम् सिंहाधिरूढामुमाम् नानाकारविशेषसौख्यजननीं देहान्तरैः संस्थिता बालामध्यमवृद्धरूपरमणिं श्रीसुन्दरीं वैष्णवीं स्त्रीरूपेण जगद्विमोहनकरीम् नौम्यहम् देवानां भयदायकौ सुकठिनौ शुम्भौ निशुम्भस्तथा नानाशस्त्रधरो रिपुद्धृतिहरौ तौ चण्डमुण्डाङ्कितौ सङ्ग्रामेऽप्यपराजितौ विकसितौ द्वौ रक्तबीजान्वितौ हत्वैवं सुबलाम् प्रसन्नवदनाम् ज्वालामुखीं नौम्यहम् संसारारणवतारिणीम् रविशिकोटिप्रभां सुप्रभा पापातङ्कनिवारिणीं हरिहरब्रह्मादिभिः संस्तुताम् दारिद्र्यस्य विनाशिनीं सुकृतीनां जाड्यं हरन्तीं भृशम् अज्ञानान्धमतेः कवित्वजननीम् ज्वालामुखेम् नूम्यहम् ज्वालामुखि महाज्वाले ज्वालापिङ्गललोचने ज्वालातेजे महातेजे ज्वालामुखि नमोस्तु ते नमो, नमो भगवति ज्वाले कालित्रिपुरसुन्दरी सर्वबीजपालयित्री ज्वालामुखि नमोऽस्तु ते आकाशे चंडिका देवी पाताले भुवनेश्वरी मर्त्यलोके जया देवी पुरसुंदरी। श्री, श्री शैले स्थिताया प्रहसीद वदना पार्वती शूलहस्ता बन्नी सूर्येन्दुनेन जननी षड्भुजा सर्वशक्ति शांडिल्येनोपनीता जयति भगवती भक्तिगम्यानुयाता सा नः सिंहासनस्था ह्यभिमतफलदा शारदा शङ्करोतु करोतु मूलाधाराद्भुतवः कलामिश्रितं भूर्भुवः स्वर् ब्रह्मस्थानात् परमगहनात् तत्सवितुर्वरेण्यम् वर्गो देवः शशिकलमयी धीमहीत्येकरूपम् धियो यो नः परमममृतम् चोदयान्नः परं तत् प्रातःकाले कुमारी कुमुदकलिकया जाप्यमालां जपन्ते मध्याह्ने प्रौढरूपा विकसितवदना चारुनेत्रा विशाला सन्ध्यायां वृद्धरूपा गलितकुचयुगे मुण्डमालां वहन्ते सा देवी दिव्यदेहा हरिहरनमिता पातु नो ह्यादिमुद्रा चतुर्भुजामर्कसहस्रकोटिभाम् त्रिलोचनां हारकिरीटशोभिताम् चतुर्मुखाङ्कोपगताम् महोज्वलाम् वेदेश्वरीम् पञ्चमुखीं न माम्यहम् वेदैरनेकैरहमेव वेद्यो वेदान्तगृद्वेदविदेव चाहम् न पुण्यपापे मम नास्ति नाशो न जन्मदेहेन्द्रियबुद्धिरस्ते पद्मासनस्थाम् करपङ्कजाभ्याम् रक्तोत्पले सन्दधतीं त्रिनेत्रा संबिभ्रतीमाभरणानिरक्ताम् पद्मावतीं पद्ममुखीं नमामि पद्मेश पद्मोद्भवपद्मबन्धोमुखाः सुराः पादरजोऽपि यस्याः चिन्वन्ताप्ता न गताश्च पारम् पद्मावती सा मम सद्मगा स्यात् देवीं शुद्धस्फटिकधवलाम् पञ्चवक्त्राम् त्रिनेत्राम् दोर्भिर्युक्ताम् दशभिरभितः शोभिताम् रत्नहारैः खाद्यं मुण्डम् शृणिममशृणम् शूलमच्छाच्छधारम् सारात्सारम्बरमनवरम् दक्षहस्तैर्वहन्ते उत्खट्वाङ्गम् कठिनविकटम् टङ्कमूर्जस्वदङ्कम् पाशं ज्ञानामृतरसमयम् पुस्तकं चाभयं च चा। कामम् वामैः शुभकरतलैर्बिभ्रते विश्ववन्द्याम् पद्माम् प्रेतोपरिकृतपदाम् सिद्धलक्ष्मीं नमामि इच्छाशक्तिप्रथमलहरीमम्बरान्तः प्रवाह गर्भीभूताम् त्रिविधमुदिताम् पञ्चधा प्रस्फुरन्ती सम्यग्देवीं स्फटिकधवलाम् शुद्धकुन्देन्दुवर्णाम् रुद्रारुढाम् दशभुजयुताम् भुजयुताम् नमामि नमामि भास्वत्समाभा विहितरविजयाम् मुण्डखण्डाबनद्धा ज्योतिर्मौलिम् त्रिनेत्राम् विविधमणिलसत्कुण्डला मण्डिताङ्गी हारग्रैवेयकाञ्ची गुणमणिनिलयामेकचित्राम्बराढ्याम् अम्बाम् पाशाङ्कुषाढ्याभयवरदकराम् सिद्धिदात्रे नमामि सन्तः शं शन्त्यमुत्तरत्रिजगति जगति मण्डलम् सारभूतम् तत्रापि क्ष्माधरं तं त्रिभुवनजननी जन्मनेयम् प्रपेदे तत्राप्याहुः शुभानाम् विघटितविपदाम् वेश्मकाश्मीरदेशम् त्वं तत्रानुग्रहार्थं प्रवहसी नमस्ते वितस्ते गंगे सारे तैलोक्यसलसुरवधू धत विस्तीर्ण तो ये पुण्य ब्रह्मस्वे हरिचरणरजोहारिणि स्वर्गमार्गे प्रायश्चित परम नस्तव जल कणिका ब्रह्म हत्याद्यघा कस्वाम स्तोत समर्थस्त्रि देवी गंगे प्रसीद दृष्टा जन्मशता धर्मम् स्पृष्टा जन्मशतत्रयम् स्नाता जन्मशतोत्थाघम् हन्ति गङ्गाकलौ युगे हरतीयं महापापम् गङ्गेश्वरसमुद्भवा मातृपितृहिते गङ्गे हरिगङ्गे नमोऽस्तु ते अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्ध्यर्थं भिक्षां देहि नमोऽस्तु ते नमः दे देवि नमः शङ्करवल्लभे नमो देवि अन्नपूर्णे नमोऽस्तु नित्यानन्दकरी नित्यानन्दगरीबराभयगरी सौन्दर्यरत्नाकरी निर्धूताखिलघोरपावनकरी प्रत्यक्षमाहेश्वरी प्रालेयाचलवंशपावनगरी काशीपुराधीश्वरी भिक्षां देहि कृपावलम्बनगरी मातान्नपूर्णेश्वरी उर्वी सर्वजनेश्वरी हिमवतः पुत्रे कृपासागरे नारी नीलसमानकुन्तलधरी नित्यान्नश्वरी सर्वत्राणगरी सदा सुखकरी काशीपुराधीश्वरी भिक्षां देहि कृपावलम्बनगरी मातान्नपूर्णेश्वरी या सा पद्मासनस्था विपुलकटितटी पद्मपत्रायताक्षी गम्भीरावर्तनाभिस्तनभरनमिता शुभ्रवस्त्रोत्तरीया या लक्ष्मीर्दिव्यरूपैर्मणिगणखचितैः स्नापिता हेमकुम्भैः सा नित्यम् पद्महस्ता मम बसतु गृहे सर्वमाङ्गल्ययुक्ता मोहान्धकारभरिते हृदये मदीये मातः सदैव कुरु वा समुदारभावे निर्मलसुप्रभाभिः शीघ्रम् विनाशय मनोगतमन्धकारम् शारदा भोजवदना वदनाम्बुजे सर्वदा सर्वदास्माकम् सन्निधिम् सन्निधिम् क्रियात् इति श्रीदेवी ध्यानरत्नमाला सम्पूर्णा